अथ श्री आनंद रामायणे कांडे सप्तम स्वर्ग ध्वजारोपण व्रत की महिमा और पौराणिक पुरुषोक्त इस स्वर्ग में बताया गया है श्री साउत्ये हन्यवनी पालो याजकान सदसस्पतीन अपूजयन महाभागान यथावत सुसमाहितः अथ चैत्रे सिते पक्षे राजानः प्रतिपत्तिथौ ध्वजानारोपयामासुर विधिना ध्वरमंडपे श्रीविष्णुदासोवाच आरोपिता ध्वजाः प्रोक्ता पार्थिवैर्यज्ञमण्डपे गुरोतेषाम् विधानं मां सम्यग् वक्तुं त्वमर्हसि श्रीरामदासोवाच सम्यक् प्रश्नः कृतः शिष्य त्वया लोको पकारगह सावधान मनःभूतवा श्रनिश्वात्वम् मायोच्यते साम्बत्सरम् ब्रतम् चेदम् निरपेयः दृष्टवा समागतम् आरोपिताध्वजः सर्वेयः यग्यवाटे तदा मुदा नो चेद्विष्णुग्रहेष्वारोपणीया ध्वजा नृभिः मधुशुक्लदशम्यां च पुण्यायां प्रतिपत्तिथौ अथवारोपणीयास्ते श्रीरामनवमी दिने वा दशम्यामाश्विने दशम्याम सिते अथ वोर्जप्रतिपदि शुक्लपक्षेऽपि भो द्विज एते काला मया प्रोक्ता व्रतस्यास्य तवाग्रतः अधुना सम्प्रवक्ष्यामि ध्वजारोपणमुत्तमम् व्रतम् पापहरम् पुण्यम् रामसन्तोषकारकम् यः विष्णुभवने ध्वजारोपणसङ्गितम् सम्पूज्यते विरिञ्चाद्यैः किमन्यैर्बहुभाषितैः हेमभारसहस्रम् तु यो दद्याच्च कुटुम्बिने तत्फलम् समवाप्नोति ध्वजारोपणकर्मणः ध्वजारोपणतुल्यम् स्यान्ना गङ्गास्नानमुत्तमम् अथवा तुलसी सेवा शिवलिङ्गप्रपूजनम् पूर्वम् पूर्व महत्तरम् सर्वपापहरम् कर्म ध्वजारोपणसङ्गितम् तानि सर्वाणि वक्ष्यामि शृणुत्वम् गदतो मम अथ चैत्रे सिते पक्षे व्रतम् हि प्रतिपत्तिथौ मधुशुक्लदशम्याम्ब नवम्याम् राघवस्य वा कार्यम् बाश्विनमासस्य दशम्याम् शुक्लपक्षके ऊर्ज शुक्ल प्रतिपदे दशम्याधीयता अवश्य चैत्र मसे ही कार्य चैतद्रतम अतिक्रांते चैत्रमासे मसे कार्य चेतरपर्वसु चैत्र, चैत्र शुक्ल प्रतिपदी प्रभाते प्रयतो नरह स्नानं कुर्यात् प्रयत्नेन दंतधावन पूर्वकम् ततः कृत्वा नित्यकर्म पश्चात् विष्णुं समर्चयेत् चतुर्भिर्ब्राह्मणेहि सार्धं कृत्वा च स्वस्तिवाचनम् नांदीश्राद्धं प्रकुर्बीत ध्वजारोपण कर्मणि ध्वजस्तम्भौ च गायत्र्या प्रोक्षयेद् वस्त्रसंयुतौ पताकयोर्लेखनीयौ बैनतेयाञ्जनीसुतौ सूर्यं चन्द्रं मारुतिं च बैनतेयम् प्रपूजयेत् धातारं च विधातारम् कुम्भकद्वये हरिद्राक्षतदूर्वाद्यैः शुक्लपुष्पैर्विशेषतः ततो गोचर्ममात्रं तु स्थण्डिलं चोपलिप्य च आधायाग्निम् स्वगृहोक्त्या घृतभागादिकं क्रमात् पायसेनैव घृतेनाष्टोत्तरम् शतम् प्रथमम् पौरुषम् सोक्तम् विष्णोर्नुकेन मन्त्रतः ततश्च वैनतेयाय स्वाहेत्यष्टाहुतिस्तदा मारुतेरष्टाहुतिश्च कृत्वा स्वाहेति होमयेत् सोमो धेनुं समुच्चार्य जुहुयात् प्रयतस्तदा सौरान् मन्त्रान् जपेत् तत्र शान्ति सूक्तानि भक्तितः रात्रौ जागरणं कुर्याद् उपकण्ठं हरेः एवम् नवदिनं कार्यं पूजनं परमोत्सवैः नवरात्रम् जागरणम् कुर्यान्नित्यम् सुकीर्तनैः ततो दशम्यामुषशि समुत्थाय ब्रती शुचिः प्रातः स्नात्वा नित्यकर्म समाप्याथ ततः परम् गन्धपुष्पादिभिर्देवानर्चयेत् पूर्ववत् क्रमात् ततो मङ्गलवाद्यैश्च शुक्लपीठैश्च शोभनैः नृत्यैश्च स्तोत्रपठनैर्नयेद्विष्णवालयम् ध्वजम् देवस्या द्वारदेशेवा शिखरेवा मुदान्वितः सुस्थिरम स्थापये छेश्या द्वाजस्तंभम सुशोभितम् गंध पुष्पाक्षतयर दीपयर दिव्यधूपयर नैवेद्यैश्च हरिं यजेत् आप्रतिपदमारभ्य दशम्यावधि सद्मनी ध्वजयोः पूजनम् कृत्वैकादश्याम् हरिसद्मनी आरोपणीयौ शिखरे पुरतो वा यथा सुखम् अथवारोपणीयौ हि दशम्यां तौ ध्वजोत्तमौ नवम्याम्बा द्वितीयायाम् चतुर्थ्यामष्टमी दिने षष्ठ्याम्बारोपणीयौ तौ पूर्वं पूज्य यथाविधि व्रतस्य प्रतिपद्येव प्रारम्भो नेतरे दिने पूर्वक्ते शुहरे है कारिया नमासे च माघासित चतुर्दशिया मेवम शंभोर ग्रीह ध्वजो नंदी भ्रिंग्यंकेताव कृत्वा रोपणीयौ यथाविधि आश्विनस्यो सिताश्तम्याम मधोर्वा गृहे नवस्यया चतुर्थ्याम हि प्रोक्तो गणपसद गृहे मार्गशीर्षे शुक्ल षष्ठ्यामेवम मार्तण्ड सद एवम् हि सर्व उत्साह दिवसेष्वपि मधूर्जाश्विनमासेषु विना विष्णोर्न चेतरे एवम् देवालये स्थाप्य शोभनौ तौ ध्वजोत्तमौ सम्पूज्य विष्णुं विधिवत् वित्तषाठ्यं विना ततः प्रदक्षिणमनुव्रज्य स्तोत्रमेतदुदीरयेत् नमस्ते पुण्डरीकाक्ष नमस्ते विश्वभावना नमस्ते स्तुहृषिकेश महापुरुषपूर्वज येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं लयमेष्यति यत्रैतत् तत्तं प्रपन्नोऽस्मि माधवम् न जानन्ति वरम् देवम् सर्वे ब्रह्मादयः सुराः योगिनो यम् प्रशंसन्ति तम् वन्दे ज्ञानरूपिणम् अन्तरिक्षम् तु यन्नाभिर्द्यौर्मूर्धा यस्य चैव हि पादादभूच्च वै पृथ्वी तं वन्दे विश्वरूपिणम् यस्य श्रोत्रे दिशः सर्वा यच्चक्षुर्दिनकृच्छसि रिक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणम् ब्राह्मणा जाता यद्बाह्वोरभवन्नृपाः वैश्यायस्यो ऋतो जाताः पद्भ्याम् शूद्रस्त्वजायत मनसश्चन्द्रमाजातो दिनेशश्चक्षुषस्तथा प्राणेभ्यः पवनो जातो, जातो मुखादग्निरजायत पापसन्दाहमात्रेण वदन्ति पुरुषम् तुयम् स्वभावविमलं शुद्धं निर्विकारं निरञ्जनम् क्षीराब्धिशायिनं देवमनन्तमपराजितम् सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम् पृथिव्यादीनि भूतानि इन्द्रियाणि च सुसूक्ष्माणि च येनासं स्तम् वन्दे सर्वतोमुखम् परमं धाम सर्वलोकोत्तमोत्तमं। निर्गुणं परमं सूक्ष्मं। प्रणतोऽस्मि पुनः पुनः निर्विकारमयं शुद्धं। सर्वतो वह्निमीश्वरम् यमामनन्ति योगीन्द्राः सर्वकारणकारणम् एको विष्णुर्महद्भूतम् पृथग्भूतान्यनेकशः भूतात्मा भुङ्क्ते विश्वभुगव्ययः निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम् ज्ञानिनाम् सर्वधर्मस्तु समे विष्णुः प्रसीदतु चतुर्भिश्च चतुर्भिश्च द्वाभ्याम् पञ्चभिरेव च हूयते च पुनर्द्वाभ्याम् समे विष्णुः प्रसीदतु ज्ञानिनां कर्मणां चैव तथा भक्तिमतां निर्णाम् गतिदाता विश्वभुज्यः समे विष्णुः प्रसीदतु जगद्धितारथं यो देह मदधाल लीलाया हरिः यमरचयन्ति विबुधाः समे विष्णुः प्रसीदतु यमामनन्ति वै सन्तः सर्वदानन्दविग्रहम् निर्गुणं च गुणाधारं समे विष्णुः प्रसीदतु परेशः परमानन्दः परात्परतरः प्रभुः चिदुरूपश्च परिज्ञेयः समे विष्णुः प्रसीदतु य इदं कीर्तयेन्नित्यं स्तोत्राणामुत्तमोत्तमम् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते य इदं कीर्तयेद्विष्णुम् ब्राह्मणांश्च प्रपूजयेत् आचार्यम् पूजयेत्पश्चाद् दक्षिणाच्छादनादिभिः ब्राह्मणान् भोजयेत् पश्चाद् भक्तितः सत्यभाषणः पुत्रमित्रकलत्राद्यैर्बन्धुभिः सहभाग्यतः कुर्बीतपार्णां शिष्य नारायणपरायणः यस्त्वेतत्कर्म कुर्वीत ध्वजारोपणमुत्तमम् तस्य पुण्यफलम् वक्ष्ये शृणुष्व सुसमाहितः वस्त्रम् ध्वजस्य सम्बद्धम् यावच्चलति वायुना तावत् स्वपापजालानि नश्यन्त्यत्र न संशयः

आरोपितम् ध्वजम् दृष्ट्वा येऽभिवन्दन्ति धार्मिकाः तेऽपि सद्योऽभिमुच्यन्ते ह्युपपातकोटिभिः आरोपितम् ध्वजं विष्णुगृहे धुन्वन् स्वकम्पटम् कर्तुः सर्वाणि पापानि धुनोति निमिषार्धतः एबं शिष्यमया प्रोक्तं यथा पृष्ठं त्वया मम ध्वजारोपणमआत्म्यं सविधानं मनोरमं समागतां प्रतिपदां ज्ञात्वा चैत्रसीतां त्रिपयहि आरोपिता ध्वजाः सर्वेर् द्वितीययायां पृथक् पृथक्

यज्ञोत्सवदर्शनार्थम् कृतमेकदिनम् नृपैः चकारराघवश्चापि पूर्वमेव ध्वजोत्सवम् माघमासे कृष्णपक्षे चतुर्दश्याम् शिवाग्रतः तदा ध्वजैर्महोच्चैस्तैः शुशुभे गगनाङ्गणम् इदं चरित्रं परमं मनोहरम् श्रीमध्वजारोपविधानसङ्गितम् पठन्ति शृण्वन्ति नराः सुपुण्यदम् भवेच्च तेषां नियतं विचिन्तनम् इति श्रीशतकोटिरामचरितान्तर्गते श्रीमदानन्दरामायणे वाल्मीकिये यागकाण्डे ध्वजारोपणव्रतं नाम सप्तमः सर्गः